युत्वा यवर्चसे यस्त्वा हृदा कीरिणा मन्यमानो मर्त्यं मर्त्योजो हवीमि जातवेदो युषो अस्मासुधेहि प्रजाभिरग्ने अमृतत्वमस्याम् यस्मै त्वगं सुकृते जातवेद उलोकमग्ने कृणवस्योणम् अश्विनगं सपुत्रिणं वीरवन्तं गोमन्तकं रयिन्नशते स्वस्ति सन्त्वाशिञ्चामि युजुषा प्रजामायुर्धनं च शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति जुमाम्बा नीलमाम्बा समेत पोलमाम्बा देवी परिपूर्णानुग्रह सिद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु समस्तजन्मङ्गलानि सन्तु सत्या एता आशिषः सन्तु सकलकल्याणसमृद्धिरस्तु देवालये दर्शनप्राप्तिरस्तु तथास्तु।